हरि ओम गुरुदेव। हरि ओम गुरु जी महोदय, नमो नमः। प्रणाम। सर्वेभ्यः हरि ओम नमस्कारः। गुरु जी, शुभ संध्या गुरु जी। शुभ संध्या। नमो नमः। नमो नमः। नमो नमः जी। नमो नमः गुरुदेव। नमो नमः। नमो नमः। स्वागतमस्ति सर्वेषां, स्वागतम् अभिनन्दनमस्ति अस्यां संस्कृत संभाषण कक्षायां सर्वेषां। धन्यवाद गुरुदेव। तो इदानीं वयम् आरम्भं कुर्मः। सर्वप्रथम सरस्वती वन्दनां वदन्तु कः करोति। अद्य सरस्वती वन्दना अस्ति सलोनी जी। जी महोदय। हाँ। या कुन्देन्दु तुषार हार धवला, या शुभ्रवस्त्रावृता, या वीणावरदण्ड मण्डितकरा, या या ब्रह्माच्युतशङ्कर प्रभृतिभिः देवैः सदा वन्दिता, सा मां पातु सरस्वती भगवती निशेषजाड्यापः निशेषजाड्यापः। शुक्लां ब्रह्मविचारसार परमा, आद्यां जगद्व्यापी पुस्तकधारिणीम् अभयदाम्, जाड्यान्धकारापहां हस्ते स्फटिकमालिकां विदधतीं, पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीम् बुद्धिप्रदां शारदां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां बुद्धिप्रदां शारदाम्। अस्तु, धन्यवादः शलोनी जी। नमो नमः। हाँ, इदानीम् अद्य धन्यवादः गीतं महोदय। जनद्वय नाम अस्ति है न। एकं तु वैखरी जी गायिष्यति, पुनः द्वितीयः कः गायति गीतम्। एकवारं संस्थान गीतिकां कः वदति। क्षम्यतां, ध्येयमन्त्रं कः वदति। अहं वदामि महोदय। वदतु। ॐ नित्यं वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं वदाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन्, आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। अस्तु, धन्यवादः आदित्य जी। इदानीं एका तु वैखरी महोदया अस्ति। वैखरी जी गीतं गायति भवती अद्य। वैखरी जी, द्वितीयः कः अस्ति। अस्तु, वैखरी जी न गायति गीतम्। और कौन गीत गा सकते हैं बढ़िया सा गीतं के गातुं शक्नुवन्ति। नूतनों में गीत कौन गा सकते हैं अच्छा, वदन्तु। कोई सा भी महोदय गीत चलेगा संस्कृत में। नहीं, संस्थान गीतिकां यत् प्रतिदिनं वयं कुर्मः। महाराज उस दिन मैम महाराज बोले थे लेकिन आया नहीं गुरुजी। अच्छा, हाँ, समूह में नहीं आया। आस्था जी, भवती गीतं प्रेषयतु एकवारम्।
समूहे गीतं प्रेषयतु। हा? अस्तु, इदानीम् अन्यः कोऽपि गायति वा? सुलेखा जी गातुं शक्नोति गीतं? सुलेखा जी गीत गा सकती हैं? आम गुरुजी अभी कोई गीत याद नहीं है मुझे। नहीं नहीं, संस्थान गीतिका जो प्रतिदिन किया जाता है यहाँ पे। अस्तु अस्तु, तर्हि संगीता महोदय गायति। आं महोदय। जी, व्यस्ता तो नास्ति, गातुं शक्नोति भवती? आं महोदय। अस्तु। श्रुतिसारभारविचारहारं ग्राहयत् प्रतिपलमलं निजसंस्कृतिं जनमोहिनीं संवर्धयत् कविकुलकलं ऋषिमुनिमहापुरुषादिभूषित संस्कृतं जनयत् श्रुतं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतं वसुधादिकविकमनीयरचना सारकङ्गुणिमन्दिरम् भवभूतिपञ्चमवेदभारत भावभावनचन्दिरम् कविकालिदासकलाकलापन् दर्शयत् कविसंश्रितं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् प्राकृतकवित्वविकासकं मृदु पालिकाव्यविभावकं पुरुषार्थपथसंसर्जकं प्रादेशिकं गुरुदर्शकं भाषाप्रसारणधर्मलीनमा लौकिकं बुधभावितं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् योगप्रयोगपुरोहितादि सुराष्ट्रवैभवरक्षकं नेत्रानिमीलितचक्षुषान्दृतमेव नेत्रविमोचकं साहित्यदर्शनमूलभित्ति नवीनकविगुणशोधकं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम्। धन्यवाद महोदय। अस्तु, धन्यवादः संगीता महोदय। सम्यक्, तो गीतमपि जातम्, इदानीम् अस्माकं पुनः स्मरणमपि भविष्यति। तो ह्यः वयं किं किं पठितवन्तः एकवारं वदामः वा? एकवारं वाक्य अभ्यासं कुर्मः पूर्वपठितस्य तत् बिन्दोः। वदन्तु महोदय। द्वितीय विभक्ति पढ़ी थी श्वा। हाँ, या द्वितीय विभक्ति अभ्यास किया था, है ना? तो अव्यय शीघ्रम मंदम उच्चै शनैः। शीघ्रम ऊंचाई। जी, तो एक बार हम एक एक वाक्य हम लोग द्वितीय विभक्ति पे बोलेंगे, फिर शीघ्रम मंदम उच्चैः शनैः। जी, वदन्तु। महिला युवकं पश्यति। सुंदरम। मालिनी सम्मार्जनीं नयति। ये वक्तुम सरला। उन्नयन्तु। जो बोलना चाहते हैं हाथ उठाइए। जी शालिनी जी, अभी सलोनी जी। जी, सरला ग्रंथालयं दर्शयति।
हाँ उत्तमम। सभी में से एक एक शब्द बोलना है ना, एक एक वाक्य। हाँ हाँ अश्वः शीघ्रं क्षम्यतां महोदय। भ्राता शीघ्रं शीघ्रं भोजनं करोति, अहं मन्दं मन्दं भोजनं करोमि। बालकं पठति, वृद्धा मन्दं मन्दं पुस्तकं पठति। काकः उच्चैः वदति, कोकिलः शनैः कूजति। सम्यक्। शिशुः उच्चैः रुदति, युवकः शनैः रुदति। सम्यक् उत्तमं। संगीता महोदय। धन्यवादः। आं महोदय। वयं संस्कृतं पठामः। माता द्रोणीं नयति, अहं भोजनं पचामि। हाँ स्वस्थ चल ठीक है। सः शीघ्रं चलति, रुग्णः मन्दं रुक चलति। 1 मिनट। घण्टिका उच्चैः ध्वनिं करोति, वृद्धः शनैः वार्ता करोति। सम्यक्। राजेश्वरी जी वदति। महिला शाटिकां पश्यति। हाँ सम्यक्। इदानीं गौतम जी वदति। मह्यम् एक निमेष ददातु, कस्यापि आवश्यकं दूरवाणी आगच्छति। भवन्तः तावत् वाक्यानि वदन्तु वा। आप लोग जब तक वाक्य बोलिए, बस 2 निमेष। हाँ अहं ग्रामं गच्छति। अहम के साथ में फलम् इच्छामि। गच्छामि गच्छामि आएगा, गच्छामि। हेलो तू भी पहना टोपी। महोदय कहाँ गए? पढ़ा स्कूल में। हेलो। हाँ जी। हाँ हरिओम। हाँ अच्छा, नहीं, वदतु। ये गौतम जी सभी वदति। अचानक चुप हो गए। हाँ गौतम जी वाक्यं वदतु। अहं ग्रामं गच्छामि। अहं फलम् इच्छामि। आरव वृक्षं सिञ्चति। युवकः शीघ्रं शीघ्रं खादति, वृद्धः मन्दं मन्दं खादति। सम्यक्। अस्तु अग्रे आदित्य जी वदति। जी महोदय। राधा ग्रन्थं लिखति, मालती पुस्तकं पठति, युवकः रोटिकां खादति, गजः मन्दं मन्दं चलति, सम्यक्। अश्वः अस्तु उत्तमं। सुगंधा जी। रमाकूपीं नयति, कारयानं शीघ्रं शीघ्रं चलति, शकटः मन्दं मन्दं चलति, डीजे यन्त्रम् उच्चैः ध्वनिं करोति। सम्यक्। यन्त्रम् उच्चैः ध्वनिं करोति। वृद्धः शनैः शनैः वदति। सम्यक् उत्तमम्। अस्तु इतोपि कः वक्तुम् इच्छति? और भी कोई बोलना चाहेंगे?
संतोष जी वदतु। हाँ संतोष जी वदतु। अहम नमो नमो महोदय, आवाज आ रही है? हाँ ध्वनि आगच्छति? आगच्छति आगच्छति। अच्छा। अहम जलम पिबामि, अहम नृत्यम न जानामि, हाँ अहम विद्यालयम गच्छामि। हाँ सम्यक् उत्तमम्। अग्रे मम्पी जी। बिडालः शनै शनै वदति, जी सिंहः उच्चै उच्चै गर्जति। हाँ सिंहः उच्चैः गर्जति न उच्चैः वदति उच्चे अथवा उच्चैः वदति किं वदामः वदति वदति। इतोपि अस्ति एकः शब्दः अहं यः उक्तवान् इदानीं विस्मृतवान्। गर्जति न। हाँ गर्जति न। मेघः उच्चैः गर्जति। अस्तु मम्पी जी। अस्तु हाँ अस्तु अस्तु। नमो नमः महोदय। मम्पी जी हाँ नमो नमः। अहम् एकं सुन्दरं शाटिकां दृश्यामि। हेलो सुनो। अहं चटकां पश्यामि, सा पाचिकां पृच्छन्ति। किं किं पुनः। सा पाचिकां पृच्छति। पाचिकां पृच्छति। हाँ चिकित्सिकां वदति। हाँ वृद्धा शीघ्रं खादति। हाँ सम्यक्। बालिका दूरदर्शनं पश्यति। अस्तु अस्तु सम्यक् उत्तमम्। इतोपि कोऽपि वदति अथवा अग्रे चलामि? आज भी कम संख्या है, मुझे ऐसा लगता है आज कम संख्या है ना? अस्तु तो इदानीं अग्रे कोऽपि वदति वा? कोऽपि वाक्यं वक्तुम् इच्छति कोऽपि नूतनेषु यथा नरहरि जी, राजेश्वरी जी? अव्यय पदों पे आपने वाक्य बोला है? बोल दिया महोदय। जी राखी जी? रूपेश जी? अहं दूरभाषयन्त्रं पश्यामि। दूरभाषयन्त्रं पश्यामि। मंडूकः मंदं मंदं चलति। हाँ वानरः शीघ्रं शीघ्रं चलति गुरुजी। बालः शीघ्रं धावति। चलति। शीघ्रं सम्यक् अस्ति वदतु। आं महोदय। इतोपि संगीता जी उक्तवती, सुलेखा जी उक्तवती वाक्यं, सुनीता जी, वैखरी जी? अहं शीघ्रं वदामि। हाँ सम्यक्, अहं शीघ्रं वदामि। वैखरी जी वदति एकं वाक्यं। वैखरी जी, सुलेखा जी? हाँ अहं मन्दं मन्दं पयोहिमं खादामि। हाँ सुलेखा जी वदतु। अहं क्षीरं खादामि, हाँ चटकः शनैः स्नेहा वदति, हाँ शिशुः उच्चै चिल्लाने को क्या बोलते हैं गुरुजी? उच्चैः ध्वनिं करोति। उच्चैः ध्वनिं करोति। हाँ
आवाज करता है ना। सम्यक। जी। तो अव्यय पदम सम्यक अस्ति सर्वेषां। समस्या तो नास्ति अव्यय पदे। न महोदय। अस्तु इदानीं वदतु। हाँ इदानीं वयम् अग्रे चलामः। अग्रिमं पाठबिन्दुः अस्ति दिग्वाचक अव्ययाः, यानी अर्थात दिग्वाचक अव्ययान् वयं पठामः। सर्वेपि म्यूट् कुर्वन्तु। अस्तु। तो दिग्वाचक अर्थात पश्यन्तु सर्वप्रथम प्रथमपटले अस्ति पुरतः पृष्ठतः। पुरतः अर्थात सामने, सर्वे ध्यानेन शृण्वन्तु। पुरतः अर्थात सामने, पृष्ठतः अर्थात पीछे। तो गृहस्य पुरतः कारयानम् अस्ति। सम्यक्। गृहस्य पुरतः कः अस्ति? गृहस्य पुरतः कारयानम् अस्ति। हाँ गृहस्य कारयानस्य पुरतः युवकः अस्ति। सम्यक्। घर के सामने कार है, कार के सामने युवक है। फिर पुनः पश्यन्तु, गृहस्य पुरतः कारयानम् अस्ति, कारयानस्य पुरतः युवकः अस्ति। गुरुजी बहुत कंफ्यूजन भरा है जी गुरुजी। हाँ बहुत कंफ्यूजन है गुरुजी इसको समझने में। तो एकदम अभी बहुत सरल तरीके से हम बताएंगे। फिर देखिए, युवकस्य पृष्ठतः कारयानम् अस्ति, अकारयानस्य पृष्ठतः किमस्ति? गृहम् अस्ति। गृहम् अस्ति। देखिए दिग्वाचक, हाँ सभी लोग ध्यान से सुनेंगे। अभी हम लोग क्या पढ़ रहे हैं? दिग्वाचक। दिग्वाचक अर्थात दिशा सूचक बिंदुओं को पढ़ रहे हैं, यानी आगे पीछे, सामने, दाएं बाएं। ठीक है, सामने पीछे, दाएं बाएं, ऊपर नीचे इत्यादि जो है बिंदु जो होते हैं उनको हम लोग यहाँ भी पढ़ रहे हैं। और इनके योग में दिग्वाचक अव्ययों के साथ सर्वदा कौन सी विभक्ति भवति? षष्ठी विभक्ति। षष्ठी विभक्ति भवति। यहाँ देखिए कारयानस्य, हमने कहा ना कारयानस्य, तो कौन सी विभक्ति हुई? षष्ठी। तो यहाँ सर्वदा हमें स्मरण रखना है कि इन सभी के योग में हम लोग कौन सा प्रयोग करेंगे? षष्ठी विभक्ति प्रयोग करेंगे। ठीक है। हाँ तो अब जैसे हम मेरे सामने, अब जैसे आप अपने लिए प्रयोग करेंगे तो फटाक से जो है, यदि आप अस्मत् शब्द बोलें, षष्ठी विभक्ति प्रयोग करें तो क्या आएगा? मम, मम पुरतः। सम्यक। मम पुरतः, मम पृष्ठतः। मम पुरतः संगणकम् अस्ति, मम पृष्ठतः भित्तिः अस्ति, अथवा मम पृष्ठतः बालकः अस्ति। एवं और अगर किसी अन्य के लिए प्रयोग आप करते हैं तो वहाँ षष्ठी विभक्ति हो जाएगी। बालकः, बालकस्य पुरतः विद्यालयम् अस्ति, बालकस्य पृष्ठतः मार्गः अस्ति। ठीक है। यदि मान लीजिए कोई स्त्रीलिंग है तो खटाक से वहाँ षष्ठी विभक्ति स्त्रीलिंग कर देंगे। उमा अथवा बालिका, बालिकायाः पुरतः विद्यालयः, बालिकायाः पृष्ठतः मार्गः अस्ति। स्पष्टता अस्ति इदानीं? आम महोदय। सम्यक् सभी को स्पष्ट है? हाँ जी। हाँ इदानीं पश्यन्तु अग्रे किमस्ति? दक्षिणतः वामतः। तो अर्थात दक्षिणतः वामतः समझ गए। दक्षिणतः अर्थात हमारा दाहिना भाग, वामतः हमारा बायां उल्टा। अस्तु। तो रामस्य वामतः सीता अस्ति। रामस्य वामतः सीता माता सीता अस्ति। हाँ पुनः पश्यन्तु, रामस्य दक्षिणतः लक्ष्मणः अस्ति। एवं रामस्य वामतः सीता अस्ति, रामस्य दक्षिणतः लक्ष्मणः अस्ति। पुनः पश्यन्तु, लक्ष्मणस्य वामतः कः अस्ति? लक्ष्मणस्य वामतः रामः अस्ति। हाँ रामः अस्ति। लक्ष्मणस्य वामतः रामः अस्ति। पुनः पश्यन्तु, सीतायाः दक्षिणतः कः अस्ति? सीतायाः दक्षिणतः रामः अस्ति। दक्षिणतः रामः अस्ति। सीतायाः दक्षिणतः रामः अस्ति। रामः अस्ति। सम्यक् स्पष्टता अस्ति?
आं महोदय। इदानीं पश्यन्तु अग्रे एकं श्लोकम् अस्ति एवं अत्र दक्षिणेन लक्ष्मणो यस्य। यह आवाज किसकी तरफ से आ रही है? कृपया म्यूट कुर्वन्तु, ध्वनि कुतः अत्र श्रूयते। हाँ, पश्यन्तु दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनम्। स्पष्टता अस्ति सर्वेभ्यः? आं महोदय। हाँ, तो दक्षिणे लक्ष्मणः अवामे जनकात्मजा जानकी। अस्तु, अपुरतः पुरतः कः अस्ति? मारुतः। सामने सामने मारुतस्य। ऐसे श्री रघुनाथ जी को मेरा प्रणाम है। हाँ, वंदे यानी प्रणाम है, नमस्ते है। ठीक है, इस प्रकार हम लोग यह प्रयोग किए। क्या क्या प्रयोग किए? पुरतः, पृष्ठतः, फिर हम लोगों ने क्या प्रयोग किया? दक्षिणतः, वामतः। अस्तु, अग्रे पश्यन्तु। उपरि अधः, तो वृक्षस्य उपरि वानरः अस्ति। सम्यक्? वानरः। कस्य उपरि वानरः अस्ति? वृक्षस्य उपरि वानरः अस्ति। हाँ, वृक्षस्य उपरि वानरः अस्ति। वानरः हाँ, वृक्षस्य अधः। हाँ, वृक्षस्य अधः। हाँ, वृक्षस्य अधः पुरुषः अस्ति। अधः पुरुषः अस्ति। हाँ, कस्य अधः पुरुषः अस्ति? वृक्षस्य अधः पुरुषः अस्ति। हाँ, वृक्षस्य अधः पुरुषः अस्ति। पुरुषः अस्ति। हाँ, पुनः पश्यन्तु अत्र किं किं वयं पठितवन्तः? पुरतः, पृष्ठतः, वामतः, दक्षिणतः, उपरि अधः। तो अभी कुछ वाक्य आप बोल सकते हैं, अपने को भी प्रयोग कर सकते हैं, किसी अन्य को भी प्रयोग कर सकते हैं। बोलिए, कोई स्थान आदि को भी प्रयोग कर सकते हैं। जैसे मान लीजिए मार्गः, मार्गस्य पुरतः नदी अस्ति, मार्गस्य पृष्ठतः वनम अस्ति। इस प्रकार के भी वाक्य बोल सकते हैं। ठीक है, वदन्तु। विद्यालयः, विद्यालय के वक्तुमिच्छन्ति? एक बार हस्तम् उन्नयन्तु। हाँ, सुगंधा जी। मम गृहस्य पुरतः मार्गमस्ति, मार्गस्य पुरतः चिकित्सालयमस्ति। चिकित्सालयमस्ति। देखिए सुगंधा जी, जब कोई चीज हम प्रथमा विभक्ति में प्रयोग करेंगे तो उसमें मकारम मा योजयतु अर्थात द्वितीयाम मा योजयतु। चिकित्सालयम अस्ति ये नहीं कहेंगे, चिकित्सालयः अस्ति, यानी जो जैसा लिंग में प्रथमा विभक्ति हो उसी को प्रयोग करना है। हाँ, वदन्तु। मम गृहस्य पुरतः मार्गः अस्ति, मार्गे पुरतः चिकित्सालयः अस्ति। मम वामतः स्यूतः अस्ति, मम दक्षिणतः ध्वनि विस्तारक यंत्रः अस्ति। यंत्रम् अस्ति। उत्तमम्। उत्पीठ। आम् महोदय। इदानीम् आदित्य जी वदति। विद्यालयस्य पुरतः बालकः अस्ति, विद्यालयस्य पृष्ठतः शिक्षकः अस्ति। विद्यालयस्य उपरि छात्राः अस्ति, छात्राः अस्ति। छात्राः अस्ति या क्या मेल खा रहे हैं दोनों एक दूसरे से? छात्राः सन्ति। छात्राः सन्ति जी महोदय, बहुवचन। छात्राः सन्ति बहुवचन। अहम् अधः अस्ति। अहम्
अधः अस्मि। ऑफ जी महोदय। अस्तु रूपेश जी वदति। वैखरी जी वदति। शिवलिङ्गस्य पुरतः नन्दी अस्ति। हाँ हाँ सम्यक्। संतोष जी वदति। मम पुरतः वृक्षा अस्ति, मम पृष्ठतः वस्त्रम् अस्ति, मम दक्षिणतः वातायनम् अस्ति, मम उपरि व्यजनम् अस्ति, मम अधः भूमि अस्ति। अस्तु सम्यक्। इदानीम् अहं नाम गुरुजी मैं वदामि। बोलूं? हाँ वो गुरुजी मोबाइल हैंग हो गया था मेरा। हाँ वदतु महोदय हाँ, अहं नाम? वदामि। रूपेश जी वदतु। मम गृहे पुरतः मम गृहस्य मम गृहस्य पुरतः मदिराशाला अस्ति। हाँ मम गृहे पृष्ठतः कारागृहे अस्ति। गृहस्य भैया गृहस्य षष्ठी विभक्ति योजयतु। क्षम्यतां गुरुजी। हाँ। मम गृहस्य वामतः विद्यालयः अस्ति। हाँ मम गुरुजी मैं भूल जाता हूँ बार बार। गृहस्य दक्षिणतः हाँ कार्यशाला अस्ति। हाँ मम गृहस्य उपरि परमेश्वर अस्ति। मम गृहस्य अद्य स्वामीनारायण अस्ति। स्वामीनारायणः अस्ति। सम्यक्। अस्तु इदानीम् अहम् अग्रे नाम वदामि। अग्रे आदित्य जी एतद् वाक्यं वदति। इस वाक्य को आदित्य जी वदति। महोदय वो पीछे क्या है? पीछे चक्रम अस्ति और आगे महिला अस्ति। जी जी महोदय। पुरतः महिला अस्ति, पृष्ठतः चक्रः अस्ति या चक्रम् अस्ति महोदय? हाँ चक्रम अस्ति, किन्तु कस्य पृष्ठतः महिला अस्ति, कस्य पुरतः चक्रम अस्ति वदतु। चक्रस्य पृष्ठतः पुरतः महिला अस्ति। हाँ महिलास्य पृष्ठतः चक्रम् अस्ति। महिला की हमने क्या बताया? महिलायाः हाँ महिला पृष्ठतः अस्ति चक्रम् अस्ति। अस्तु महिलायाः चक्रं पृष्ठतः हाँ पर्याप्तं। पृष्ठतः चक्रम् अस्ति। हाँ हाँ पर्याप्तं। लक्ष्मी जी वदति इदानीम् अग्रे। लक्ष्मी वदति इन वाक्यों को देखकर। हाँ महोदय। वदतु वाक्यं वदतु। महोदय ऑटो को क्या बोलेंगे? ऑटो यानम अथवा त्रिचक्रिका यानम। ऑटोयानस्य ऑटोयानस्य पुरतः द्विचक्रिकस्य द्विचक्रिका अस्ति। हाँ कृपया महोदय आप म्यूट करोतु। अगर आप बता देंगी ना इनको तो ये फिर वो शुद्ध नहीं अपने से कर पाएंगे, है ना संतोष महोदया? ठीक है, हम चाहते हैं कि अपने से शुद्ध करेंगे तो इनको स्मरण रहेगा कि हमने यहाँ शुद्धि की थी। हाँ लक्ष्मी वदतु। हाँ महोदय। पृष्ठतः ऑटोयानम् अस्ति। हाँ सम्यक्। इदानीम् अग्रे ज्योतिबा जी गौतम जी वदति। गौतम जी भवान् वदतु एतत्। महोदय अहं वदामि। हाँ गौतम जी वदति अनन्तरं भवान् वदतु। ऑटोयानस्य दक्षिणतः द्विचक्रिका। वदतु गौतम जी। त्रिचक्रिका वामतः गजः अस्ति। त्रिचक्रिका दक्षिणतः द्विचक्रिका अस्ति। देखिए हम लोग षष्ठी विभक्ति लगाना भूल जाते हैं।
त्रिचक्रिका है त्रिचक्र तो त्रिचक्रिकायाः, यदि स्त्रीलिंग है त्रिचक्र और यदि पुल्लिंग है तो ऑटो यानस्य, स्कूटर यानस्य अथवा स्कूटी यानस्य अथवा गजस्य, गजः गजस्य। अस्तु। त्रिचक्र जी महोदय। हाँ त्रिचक्रिका अस्तु, अनन्तरं वदतु भवान्, वाक्यं वदतु। हाँ, ज्योतिबाजी वदतु। आं महोदय, भगवान् शङ्करस्य दक्षिणतः मारुति अस्ति। कः अस्ति? भगवान् शङ्करः शिवस्य, मारुति शिवस्य कः अस्ति? शिवस्य दक्षिणतः मारुति अस्ति। शिवस्य वामतः राम अस्ति। रामः अस्ति। अस्तु। शिवस्य पुरतः शिवलिङ्गम् अस्ति। हाँ, शिवलिङ्गम् अस्ति। शिवस्य उपरि चन्द्रम् अस्ति। हाँ, चन्द्रः अस्ति। अस्तु, सम्यक्। इदानीम् अग्रे धन्यवादः महोदय। मम्पी जी वदति। महादेव शङ्करस्य दक्षिणतः त्रिशूलम् अस्ति। महादेव शङ्करस्य वामतः गणेशः अस्ति। सम्यक्। महादेव शङ्करस्य हस्तस्य उपरि डमरुः अस्ति। महादेवः ढक्कः अस्ति। महादेव शङ्करस्य और नहीं आता है। पर्याप्तम्, एतदेव सम्यक् अस्ति। इदानीम् एतद् वदति मनीष जी। मनीष जी वदतु। नरहरि जी। महिलायास्य उपरि महिलायाः जी महोदय, महिलाया उपरि घटः अस्ति। मन्दिरस्य पुरतः महिलाया अस्ति। महिला अस्ति। अस्तु, सम्यक्। महिलाया वामतः पुरुषः अस्ति। पुरुषः बालकः अस्ति। सम्यक्। इदानीम् अग्रे नीलम जी वदति। नीलम यादव जी, द्वितीयम्। ये भी जो भी हम लोग पुरतः, पृष्ठतः इत्यादि पढ़ रहे हैं ना, ये भी सभी अव्यय पद हैं, ठीक है ना। दिग्वाचक अव्ययाः अव्ययपदम् सन्ति एते। अस्तु। प्रमिला जी वदति एतद्। प्रमिला जी, गजः नमो नमः महोदय। नमो नमः। आं महोदय, गजस्य उपरि बालकाः बैठने को बोलेंगे तिष्ठति सन्ति। गजस्य उपरि बालकाः सन्ति। सम्यक्। अग्रे वदति राजेश्वरी जी। उष्ट्रस्य उपरि पुरुषः अस्ति। सम्यक्, पुरुषः अस्ति। उष्ट्रः उष्ट्रस्य उपरि। राखी जी वदति अग्रे। राखी जी। मुझसे तो बोला नहीं जा रहा। गुरुजी, यहाँ तो कौन किसके ऊपर है पता नहीं चल पा रहा है। लोकयानम उपरि जनाः सन्ति, तो क्या कहेंगे? लोकयानस्य उपरि जनाः सन्ति। हाँ, संतोष जी बोलेंगे। संतोष जी वदतु। लोकयानस्य उपरि जनाः सन्ति। हाँ, द्वितीयं वयं यात्रिकाः अपि वक्तुं शक्नुमः। अस्तु। हाँ,
अस्तु इदानीम् अग्रे पश्यामः। एतद् वदन्तु, एतद् राखीजी भवती वक्तुं शक्नोति एतत् वाक्यं? रूपेश जी वदति? राखी जी वदति। गुरुजी मैं बोलूं? बोलू गुरुजी मैं? एक निमेष, राखी जी वदति प्रथमं। रेलयानस्य उपरि जनाः सन्ति। वाह सुन्दरम्, उत्तमम्। रूपेश जी वदति एतत्। गुरुजी इसमें क्या बताऊं जी? अत्र वदतु, वाक्यं वदतु। वृक्षस्य उपरि कः वृक्षस्य उपरि आकाशमण्डल अस्ति। आकाशः अस्ति। अस्तु वदतु, वृक्षस्य अधः किम् अस्ति? वृक्षस्य अधः भूमि अस्ति। भूमिः अस्ति, सम्यक्। सलोनी जी वदति। पश्यामि यद्य सलोनी जी वक्तुं शक्नोति वा न? जी महोदय। ग्रन्थाः अत्र विवेकचूडामणि अस्ति। अस्तु, विवेकचूडामणि, पुनः सौन्दर्यलहरी, श्रीमद् वाल्मीकि रामायणम् अस्ति, पुनः श्रीमद् भगवद्गीता, पुनः श्रीमद् भगवत् महापुराणम्। एवं तो वयं विभक्त्याः ध्यानम् अत्र दद्मः। अस्तु सलोनी जी वदतु। जी महोदय। विवेक चूड़ामण्याः अधः सुंदरी लहरी पुस्तिका अस्ति। सलोनी जी, विवेक चूड़ामणि अस्ति न, मणि भवति, तो यदा कारणम् अन्ते ह्रस्व इकारः अस्ति तो किं भविष्यति जानन्ति? चूड़ामणेः रूपं किं भविष्यति? विवेक चूड़ामणेः अधः षष्ठी विभक्ति। यथा हरे भवति ना, हरि का रूप अगर आप देखेंगे हरे भवति, तो वयं किं वदामः? सौन्दर्य लहरी अस्ति। एवं वदतु, पुनः वदतु। विवेक चूड़ामणिः अधः सौन्दर्य लहरी अस्ति। तो सौंदर्य लहरी दीर्घ मात्रा है सौंदर्य लहरी में। जी जी। तो ये सौंदर्य लहर्याः ऐसा होगा ना? आम आम। सौंदर्य लहर्याः अधः वाल्मीकि रामायणम् अस्ति। सुंदरम। वाल्मीकि रामायणस्य अधः श्रीमद्भगवत् गीता अस्ति। श्रीमद्भगवद्गीतायाः अधः श्रीमद्भगवद् महापुराणम् अस्ति। वाह सुंदरम। अब इसके ऊपर की जो भाग है, ऊपर का जो क्रम है उसको बोलेंगे। जी जी। सलोनी जी के बाद कौन है? संगीता महोदय वदति ऊपर के भाग को, नीचे से ऊपर। आम महोदय। श्रीमद् भगवत् महापुराणायाः उपरि महापुराणस्य उपरि श्रीमद् भगवद्गीता अस्ति। श्रीमद् भगवद्गीतायाः उपरि श्रीमद् वाल्मीकि रामायणः अस्ति। श्रीमद् वाल्मीकि रामायणस्य उपरि सौन्दर्य लहरी अस्ति। सौन्दर्य लहर्याः उपरि विवेक चूड़ामणि अस्ति। उत्तम, सम्यक् अस्ति। स्पष्टता अस्ति सर्वेभ्यः? सभी को स्पष्टता है? इदानीम् अग्रे पश्यामः। इदानीं वयम् अग्रे तसिल प्रत्ययं प्रति गच्छामः। तो जो मान लीजिए रह गए हैं, जैसे अभी कौन कौन? संतोष जी रह गए हैं। संतोष जी ने तो बोल दिया था। सुगंधा जी, सुनीता जी, वैखरी जी, आपका नाम हम आगे ले लेंगे, ठीक है? तो इदानीं पश्यन्तु, वयं तसिल प्रत्ययं पठामः। किं? तसिल। तसिल किं भवति जानन्ति? तसिल प्रत्ययः पंचमी विभक्त्याः बोधकः, अर्थात पंचम्याः बोधकः अस्ति। यानी उस तसिल प्रत्यय तो है, किंतु उसका सारा जो भी अर्थ है वह पंचमी के जैसे होगा, उसी प्रकार निकलेगा, ठीक है? यानी अलग के अर्थ में हम निकालेंगे, क्योंकि जानते हैं आप पंचमी विभक्ति अलग के अर्थ में होता है।
कोई चीज किसी से अलग हो रही है तो उस योग में हम क्या करते हैं, बताइए? पंचमी विभक्ति, ठीक है। तो इदानीं पश्यन्तु, बालकः गृहतः, ठीक है, गृहं गृहतः विद्यालयः गच्छति। अब यहाँ विद्यालयः है, तो हमने आपको बताया है कि कहीं हम जाएंगे तो कहीं जाने के योग में हम कौन सी विभक्ति प्रयोग करते हैं? द्वितीय विभक्ति। हाँ, कहीं से एकदम, कहीं को जहाँ से जाएंगे। जाते हैं पंचमी, और जहाँ सम्यक, से तो जाते हैं द्वितीय उसमें विभक्ति द्वितीय। का हम प्रयोग करते हैं, ठीक है ना। सभी लोग फिर से सुनेंगे। जब हम कहीं को जाएंगे तो द्वितीय। तो बालकः, बालक कहाँ से जा रहा है? घर से जा रहा है। तो कहाँ को जा रहा है? विद्यालय को जा रहा है। तो बालकः गृहतः विद्यालयं गच्छति। पश्यन्तु, विद्यालयम, ठीक है। पुनः विद्यालयतः। अब देखिए, जहाँ से विद्यालय को गया, अब विद्यालय से वो कहीं और जाएगा, तो विद्यालय में क्या लग जाएगा? अंतिम में जो तह है अर्थात तहसील है, वह हम उसको वहां लगा देंगे। तो क्या हो जाएगा? विद्यालयतः, विद्यालयतः संगणक कक्ष्याम गच्छति। यहाँ भी देखिए द्वितीय लग गई। अब इस द्वितीय जो संगणक कक्ष्याम गच्छति, अब संगणक कक्षा से यानी उस क्लास से वो कहीं और जाएगा। तो किम बदामः? संगणक कक्ष्यातः, ठीक है, संगणक कक्ष्यातः उद्यानं गच्छति। सम्यक्। पुनः उद्यानतः मंदिरं गच्छति। मंदिरतः पुनः कुत्र आगच्छति? वदन्तु। गृहम् आगच्छति। गृहम् आगच्छति। सम्यक् स्पष्टता अस्ति वा न? जी महोदय। कोऽपि एकः वदति वा एतत् पूर्णं यथा अहम् उक्तवान्? जैसे हमने कहा, कोई बोल सकते हैं? जी महोदय। हाँ, सलोनी जी वदतु। बालकः गृहतः विद्यालयं गच्छति। विद्यालयतः संगणकक्षायां गच्छति। संगणकक्षायातः उद्यानं गच्छति। उद्यानतः मंदिरं गच्छति। मंदिरतः पुनः गृहम् आगच्छति। सम्यक्, उत्तमम्। ठीक है, स्पष्टता अस्ति सर्वेभ्यः। अच्छा, तहसील की एक और खास बात बताएं। पंचमी विभक्तियों में तो लिंग का परिवर्तन होता है, यानी अगर स्त्रीलिंग है तो वहाँ स्त्रीलिंग का पंचमी विभक्ति हम लोग प्रयोग करेंगे। न पुल्लिंग है तो पुल्लिंग नपुंसक लिंग समान रूप से चलते हैं, तो इसीलिए वहाँ पुल्लिंग और नपुंसक लिंग का प्रयोग। किंतु यहाँ तहसील में त्रिषु लिंगेषु समानं भवति। सम्यक्। पुल्लिंगः भवतु अथवा स्त्रीलिंगं भवतु अथवा नपुंसकलिंगं, सर्वत्र समानं भवति तहसील प्रत्ययः। अब यहाँ देखिए संगणक कक्षा, तो क्या है यह स्त्रीलिंग, किंतु हमने यहाँ तहसील प्रत्यय प्रयोग किया तो क्या किया? संगणक कक्षातः। नपुंसक लिंग आसीत उद्यानम, तो हमने क्या प्रयोग किया? उद्यानतः। विद्यालयतः पुल्लिंगम आसीत तो विद्यालयतः। एवं सम्यक् अस्ति। जी इदानीम् अग्रे पश्यन्तु। अग्रे गोपालः कुतः गच्छति? ठीक है, वाराणसीं गच्छति। गोपालः वाराणसीं गच्छति। वदन्तु, सर्वे मिलित्वा वदन्तु। वाराणसीतः कुत्र गच्छति? वाराणसीतः प्रयागं गच्छति। प्रयागं गच्छति। अच्छा, वदन्तु प्रयागतः कुत्र गच्छति? प्रयागतः हरिद्वारं गच्छति। अच्छा, हरिद्वारतः कुत्र गच्छति? हरिद्वारतः ऋषिकेशं गच्छति। ऋषिकेशः गच्छति। कोई ऋषिकेशः कह रहे हैं, क्या यह शुद्ध है? ऋषिकेशम। तो जो भी ऋषिकेशः कह रहे हैं उसको शुद्ध करेंगे ऋषिकेशम। ठीक है, फिर बताइए। गोपालः ऋषिकेशः बद्रीनाथः गच्छति। बताइए, शुद्धं कुर्वन्तु। गोपालः बालकः ऋषिकेशतः बद्रीनाथं गच्छति। सम्यक्। पुनः केशतः
बद्रीनाथम गच्छति। हाँ बद्रीनाथ बालकाः बद्रीनाथतः केदारनाथं गच्छति। केदारनाथं गच्छति। अग्रे वदतु। बालकाः केदारनाथतः वृन्दावनं गच्छति। वृन्दावनं गच्छति। हाँ अग्रे। बालकाः वृन्दावनतः अयोध्यां गच्छति। इदानीं सर्वे म्यूट कुर्वन्तु, सभी लोग म्यूट कर लीजिए कृपया। अभी सुगंधा जी 3 लोग बचे थे ना, तो सुगंधा जी एतत् पूर्णं पठति। अभी सुगंधा जी भवती पूर्णं पठतु। गोपालः कुत्र गच्छति, कुतः कुत्र गच्छति एवं सर्वं वदतु। गोपालः वाराणसीतः प्रयागं गच्छति। गोपालः प्रयागतः हरिद्वारं गच्छति। गोपालः हरिद्वारतः ऋषिकेशं गच्छति। गोपालः ऋषिकेशतः बद्रीनाथं गच्छति। गोपालः बद्रीनाथतः केदारनाथं गच्छति। गोपालः केदारनाथतः वृन्दावनं गच्छति। गोपालः वृन्दावनतः अयोध्यां गच्छति। गोपालः अयोध्यातः वाराणसीं पुनः आगच्छति। सम्यक्। इदानीम् अग्रे सुनीता जी वदति मातुलः कुतः आगच्छति अथवा मातुलः कुतः स्थानतः आगच्छति। तो प्रश्न, जब हम लोग प्रश्न करेंगे ना तशील प्रत्यय में, वैसे यहाँ पंचमी का भी प्रश्न है और पंचमी का एक और प्रश्न है कस्मात् आगच्छति। ठीक है, तो अत्र पश्यन्तु मातुलः कुतः स्थानतः आगच्छति। तो मातुलः मथुरातः आगच्छति। मातुलः प्रयागराजतः आगच्छति। मातुलः देहलीतः आगच्छति। मातुलः अयोध्यातः आगच्छति। ठीक है, स्पष्ट सभी को। तो सुनीता जी भवती वदतु एक बारं मातुलः कुतः कुतः आगच्छति। मातुलः मथुरात् आगच्छति। मथुरात् क्या बोला? हाँ अग्रे। अस्तु सुनीता जी एक ही वाक्य बोल के अस्तु। वैखरी जी भवती वदतु, पूर्णं वदतु भवती। विद्यालयः, पाकशाला, वनं, नदी इत्यादि सर्वं। वैखरी जी। मातुलः विद्यालयः आगच्छति। गड़बड़ अशुद्धं। मातुलः विद्यालयम् आगच्छति। विद्यालयतः पाकशालाम् आगच्छति। पाकशालातः वनम् आगच्छति। वनतः नदीम् आगच्छति। नदीतः पाठशालाम् आगच्छति। पाठशालातः काशीम् आगच्छति। काशीतः पुरीम् आगच्छति। पुरीतः गृहम् आगच्छति। सम्यक्, पुरीतः गृहम् आगच्छति। उत्तमं वैखरी जी, सुंदरं। सम्यक् स्पष्टता अस्ति सर्वेभ्यः। सुनीता जी आपको भी स्पष्ट है? अस्तु। इदानीम् अग्रे पश्यन्तु। फलं वृक्षः पतति। अब जिसका हम नाम लेंगे शीघ्र शीघ्र बोलते जाएंगे। ठीक है, हाँ सुनीता जी वदति। फलं वृक्षं पतति। यही वाक्य होगा सुनीता जी, शुद्धम अस्ति वाक्यम। अभी हमने कौन सा प्रत्यय पढ़ा, उसी प्रत्यय को यहां लगाना है वृक्ष के साथ। सुनीता जी म्यूट। ता प्रत्यय। हाँ तो वही लगाइए। फलम वृक्षात् फलं पतति। वृक्षतः पतति। सम्यक्।
सुगंधा जी अग्रे वदति। पुस्तकं शीततः पतति। हाँ, संतोष जुनेजा जी वदति। जलम मेघताः पतति। संगीता जी वदति। दन्तः मुखतः पतति। सलोनी जी वदति। पात्रं हस्ततः पतति। हाँ, रूपेश जी वदति। वस्त्रं पेटिकातः स्वीकरोति। हाँ, राखी जी वदति। पुष्पं वाटिकातः स्वीकरोति। राजेश्वरी जी वदति। जलं द्रोणीतः स्वीकरोति। सुंदरम। अग्रे प्रमिला महोदया वदति। आं महोदय। यात्रिकः पुरीतः हाँ, आगच्छति। नीलम जी वदति। नरहरि जी वदति। विद्वान् काशीत् आगच्छति। हाँ, काशीत न काशीतः अस्तु। सम्यक् उत्तमं। सम्यक् महोदय। हाँ, इदानीं पश्यन्तु, एतत् तसल् प्रत्ययः आसीत्। इदानीं वयं तसिल् प्रत्ययके हि समकक्ष अत्र इतः, तत्र ततः, कुत्र कुतः एतत् पठामः। अर्थात अत्र का मतलब है यहाँ, और जब हम यहाँ से लगा दें, क्या लगा दें? यहाँ से, वहाँ से, कहाँ से, तो इस योग में हम लोग ततः, कुतः, इतः। तो यहाँ देखिए अत्र का साथी क्या है? इतः है। क्या है? इतः। तत्र का साथी क्या है? ततः। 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 कुत्र इत्यस्य मित्रं कः? कुतः। कुतः। सम्यक् पश्यन्तु, महिला वदति अहम् अत्र अस्मि। महिला किं वदति? अहम् अत्र अस्मि। इदानीं महिला वदति अहम् इतः, यानी वो जहाँ है या आप जहाँ हैं, आप सब जहाँ हैं, अहम् इतः तत्र गच्छामि। तत्र अर्थात, तत्र का अर्थं जानन्ति सर्वे? तो तत्र अर्थात वहाँ। तत्र अहं इतः तत्र गच्छामि। पुनः प्रश्नः भवति, अहम् इतः कुत्र गच्छामि? वदन्तु। अहम् इतः अहं तत्र गच्छामि। अहम् इतः तत्र गच्छामि। सम्यक्। पुनः प्रश्नः भवति, अहं ततः कुत्र गच्छामि? कुत्र गच्छामि? अहं ततः मन्दिरं गच्छामि। मन्दिरं गच्छामि। अहं ततः मंदिरम गच्छामि। सम्यक अस्ति। इदानीं यानी आप जहाँ है, जैसे मान लीजिए आप घर हैं, कोई पूछा कि भाई आप यहाँ से कहाँ जा रहे हैं, है ना? सामान्य सी बात है कि माता पिता या कोई भी भाई बहन पूछ लेते हैं कि भैया आप यहाँ से कहाँ जा रहे हैं, तो हम लोग कहते हैं ना मैं यहाँ से वहाँ जाऊँगा, ऐसा बोलते हैं। तो उसी के प्रयोग में हम इस बिंदु को प्रयोग करेंगे। अहम इतः आपणम गच्छामि अथवा तत्र गच्छामि। ठीक है। पुनः ततः विद्यालयम गच्छामि, यानी आप उसको संकेत कर सकते हैं कि मैं यहाँ से बाजार जाऊंगा और वहां से विद्यालय को जाऊंगा और वहां से घर आऊंगा। तो अहम इतः आपणम गच्छामि, ततः विद्यालयम गच्छामि, ततः गृहम आगच्छामि। अब किसी ने पूछा कि भैया कुतः गृहम आगच्छति, कहाँ से घर आ रहे हैं आप, तो शीघ्र उनको बता दीजिए। अहम ततः अर्थात विद्यालयतः गृहम आगच्छामि। सम्यक् अस्ति? आम् महोदय। समझ में आगतम अस्ति वा न? महोदय
तो एक बार वाक्यानि वदन्ति वा? वाक्य बोलेंगे तो हम समझ जाएंगे कि हाँ आपको समझ में आ गया। आं महोदय। हाँ वदतु वैखरी जी। अहं ततः कार्यालये गच्छामि। हाँ कार्यालयम। रूपेश जी। जी। अहम इतः मदिराशालायां गच्छामि। हाँ भवान मधुरा शालायां ततः गच्छति। कारागृहे गच्छामि। अच्छा अस्तु। संगीता जी वदति। ततः मंदिर गच्छामि। हाँ। संगीता जी। आं महोदय। अहं गृहे अस्मि। अहम् इतः कार्यालयं गच्छामि। अहं ततः आपणं गच्छामि। सम्यक। नरहरि जी। अहम् इतः महाविद्यालयं गच्छामि। अहं ततः गृहं गच्छामि। सम्यक। अग्रे सलोनी जी। अहं गृहतः विद्यालयं गच्छामि। अहं विद्यालयतः आपणं गच्छामि। सम्यक। अहम् आपणतः गृहं पुनः आगच्छामि। सुंदरम। सम्यक अस्ति। अहम् इतः हाँ संस्कृत सम्भाषणं गच्छामि। अहम् इतः विद्यालयं गच्छामि। सम्यक। सम्यक अस्ति। इदानीम् अग्रे पश्यन्तु। अग्रे अस्ति बहिः अन्तः अथवा अन्तः बहिः। तो गृहस्य अन्तः, जब हम लोग अंतः के योग में बोलेंगे तो उस योग में षष्ठी विभक्ति लगेगी अर्थात घर के अंदर। और जब बाहर बोलेंगे अर्थात बहिः का प्रयोग करेंगे तो वहां तुरंत कौन सी विभक्ति लग जाएगी? पंचमी, अर्थात वहां तसिल प्रत्यय लगा देंगे। गृहतः बहिः। और अंदर प्रयोग करेंगे तो क्या प्रयोग करेंगे बताइए? सर्वे वदन्तु। षष्ठी विभक्ति। गृहस्य अन्तः। गृहस्य अन्तः माता अस्ति। गृहतः बहिः पिता अस्ति। गृहस्य अन्तः भगिनी अस्ति। गृहतः बहिः भ्राता अस्ति। गृहस्य अन्तः मातुलः अस्ति। गृहतः बहिः मातुलानि अस्ति। सम्यक् अस्ति। एवमेव सुरेखा अन्तः अस्ति। उमा बहिः अस्ति। निधि अन्तः अस्ति। सीता बहिः अस्ति। गीता अन्तः अस्ति। रमा बहिः अस्ति। एवं अन्तः बहिः। स्पष्टता अस्ति सर्वेभ्यः? महोदय। हाँ पश्यन्तु। जी महोदय। गृहस्य अन्तः गृहस्य बहिः। तो मैं सभी वस्तु नाम लूंगा। यदि अंदर है तो आपको बोलना है क्या? गृहस्य अन्तः। यदि बाहर है तो आपको क्या प्रयोग करना है? गृहतः बहिः। सम्यक। वदन्तु दन्तकूर्चः। शीघ्रं शीघ्रं इसको सोचने समाप्त कर दे क्योंकि समय भी हो गया। गृहस्य अन्तः दन्तकूर्चः अस्ति। पत्रिका। गृहस्य अन्तः गृहस्य अस्ति। गृहस्य अन्ते ऊर्जः। वाहनम्। गृहस्य अन्तः वाहनम् अस्ति। मापिका। गृहस्य अन्तः वाहनम् अस्ति। गृहतः मापिका अस्ति। गृहतः। हाँ संदंसिका। तन्दिष्का अस्ति। यन्त्रम्।
गृहस्य अन्तः गृहस्य अन्तः यन्त्रम् यन्त्रम् अस्ति अन्तः यन्त्रमस्ति आलः गृहस्य अन्तः कला अस्ति आसन्दः अन्तः आसन्दः अस्ति अस्ति विमानम् गृहस्य गृहतः बहिः विमानम् अस्ति मार्गः गृहतः बहिः मार्गः अस्ति कारयानम् गृहतः बहिः कार्यानम् अस्ति गृहस्य अन्तः दण्डः अस्ति दूरदर्शनम् गृहस्य फेनकम् गृहतः बहिः फेनकम् अस्ति गृहतः बहिः फेनकम् अस्ति दर्पणः गृहस्य अन्तः दर्पणः अस्ति गृहस्य अन्तः दर्पणः अस्ति वस्त्रम् गृहस्य अस्ति स्थालिका गृहस्य बहिः स्थालिका अस्ति द्रोणी गृहस्य अन्तः स्थालिका गृहस्य अन्तः द्रोणी अस्ति द्रोणी अस्ति स्यूतः गृहस्य अन्तः स्यूतः अस्ति चषकः गृहस्य अन्तः चषकः अस्ति वृक्षः गृहतः बहिः वृक्षः अस्ति कर्तरी गृहतः बहिः कर्तरी अस्ति गृहतः बहिः कर्तरी अस्ति उत्पीठिका गृहस्य अन्तः उत्पीठिका अस्ति सम्यक् स्पष्टता अस्ति गृहस्य अन्तः बहिः गृहतः बहिः तो महोदय आज इतना ही करें जी कल हम लोग पंचमी विभक्ति भी साथ में अभ्यास कर लेंगे ठीक है तो आज जो जो बिंदु पढ़े इस पे कल हम लोग वाक्य बोल पाएंगे बोलेंगे वाक्यानि वदामः जी महोदय बोल ओम महोदय वाक्यानि वदामः हाँ अस्तु तो इदानीं प्रश्नः अस्ति कस्यापि